श्रीवराहस्तोत्रम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तारा माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तारा माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तारा माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं। विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं। वन्दे वाराहरूपिणं। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन्। परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं। श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन्। परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं। श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन्। परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं। श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते। यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं। वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं। श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकां हितं विष्णुं वन्दे वाराहरूपिणम्। श्रीमत्परमहंस परिव्राजकाचार्य सद्गुरु भगवान श्रीधर स्वामी महाराज विरचितं श्रीवराह स्तोत्रम्। श्रीवराहार्पणमस्तु।